ॐ नमो गणपतये नमः। इक्ष्वाकुरुतवाच नमस्कृत्यं महादेवं स्तोष्याहं तो विनायकम् अभिषेके सदा तेन स्तुतः स्कन्देन जः पुरा यशस्करणे पुण्येन यशसा ब्रह्मचारिणा कार्यार्थसिद्धये पूर्वं तं नमामि विनायकं महागणपतिं सुरमर्जितं जयवर्धनम्। एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजम् तीक्ष्णं त्रिशूलहस्तं च रक्तनेत्रं वरपदम् अम्बिकेयं शङ्कुकर्णं प्रचण्डं चण्डनायकम् आरक्तं दण्डिन चैव वह्निवक्त्रं हृदयव्यम् अनर्जितो विघ्नकरः सर्वकार्येषु नृणां तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं मदमतं विरूपाख्यं भववक्त्रसमुद्भवं सूर्यकोटिप्रकाशं भिन्नाञ्च न च यपं ध्रुवं सुनिश्चलं शान्तं तं नमामि विनायकं। नमस्ते गजरूपाय गणानां पतये नमः। मेरुमन्दररूपाय नमः कैलासवासिने। विरूपाय स्वरूपाय नमस्ते ब्रह्मचारिणे। भक्तप्रियाय देवाय नमस्तुभ्यं विनायकं। त्वया पुरातुं सर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रसिताः सर्वदानवाः। ऋषीणां देवतानां च न्यायकृत्यं प्रकाशितं यत्स्तः सुरैरग्रैः पूज्यसे त्वं भवात्मजम्। त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिण्यं कार्यार्थी रक्तकुसुमैः रक्तचन्दनभारिभिः रक्ताम्बरधरो भूत्वां चतुर्थ्यामर्चये जपं त्रिकालमेककालं वानियतो नियतासनः स्तोत्रेणानेन जः स्थितौ नरे विन्दति वाञ्छितं राजनं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं वा सर्वविधिविघ्नेश वश्यं कुर्यस्य राष्ट्रकम् अविघ्नसत्ततं तस्य कुरु विघ्नविनायकम्। जेन त्वं संस्तुतो भक्त्यं पूजितश्च विशेषतः यत्फलं सर्वतीतेषु सर्वयज्ञेषु सत्फल यत्फलं तत्फलं सर्वसमवाप्नोति।